आदौ मुख्यवार्ताः। सहकारिता क्षेत्रस्य संवर्धनाय वित्तीयानुदान वृद्धि विधेयकं संसदा पारितम्। गृहमन्त्री अमितशाहः प्रोक्तवान् यत् सर्वकारः सर्वेषु विषयेषु चर्चायै सन्नद्धः। संसत् सञ्चालनाय विपक्षात् विहितः आग्रहः। युवानः आत्मचरितानि पठेयुः, रील्स इति युगस्य लघुमार्गान् परिहरेयुः इत्यगादीत् प्रधानमन्त्री नरेन्द्र मोदी। हर घर तिरंगा इत्यभियानं गतिं भजते। उपराष्ट्रपतिः सीपी राधाकृष्णनः अवदत् यत् वन्दे मातरम् इति भावना राष्ट्रियात्मनः सशक्तीकरणं करोति। अमेरिकादेशस्य सेंट लुइस नगरे आयोज्यमानस्य सिंकफील्ड चषकस्य द्वितीये चक्रे भारतीय ग्रैंडमास्टर आर प्रज्ञानानन्द जावाखिर सिन्दारोव इत्येतं पराजितवान्। अपि च राष्ट्रमण्डल स्पर्धायां भारतीयदलेन नाइजीरियायाः लागोस नगरे तृतीय दिवसे स्वायत्तीकृतानि 5 पदकानि। अथ वार्ताः विस्तरेण। लोकसभया अद्य वैदेशिक अंशदान संशोधन विधेयकं 26,200 विस्तृत परीक्षणाय संयुक्त संसदीय समितये प्रेषितम्। एतत् विधेयकं 10,200 वर्षस्य मूलाधिनियमस्य संशोधनार्थम् आनीतमासीत्। अस्य विधेयकस्य मुख्योद्देश्यं वैदेशिक अनुदानानां प्रयोगम् अधिकाधिकं पारदर्शिकम् उत्तरदायित्वपूर्णं च विधातुम् अस्ति। गृहराज्यमन्त्री नित्यानन्द रायः व्यापक परामर्शार्थम् एतं विधेयकम् उभयोः सदनयोः संयुक्त संसदयुक्तायाः जेपीसी समित्याः पार्श्वे प्रेषयितुं प्रस्तावम् उपस्थापितवान्। तेनोक्तं यत् अस्यां समितौ लोकसभायाः 21 सदस्याः अथ च राज्यसभायाः 10 सदस्याः भविष्यन्ति। रायः असूचयत् यत् एषा समितिः शीतकालीन सत्रस्य प्रथमसप्ताहस्य अन्तिमदिनाङ्कं यावत् स्वकीयं वृत्तं सदने उपस्थापयिष्यति। प्रधानमन्त्री नरेन्द्र मोदी अद्य यूनाम् आह्वानम् अकरोत् यत् ते स्वीय प्रेरणास्रोतसाम् आत्मचरितानि पठेयुः। सहैव अन्तर्जालीयेऽस्मिन् युगे जीवनस्य लघुमार्गान् परिहरेयुः। तेन विकसित भारतस्य सङ्कल्पम् अग्रे नेतुं कर्मठ युवकानाम् अविरत आवश्यकतायाः उपरि अपि बलं प्रदत्तम्। सः तादृशस्य वंशस्य निर्माणाय आह्वानम् अकरोत् यः बाधाः परिहार्य राष्ट्रिय आत्मनिर्भरतायाः मार्गे धैर्यपूर्वकम् अग्रे सरेत्। हमें भविष्य में कोविंद जी जैसे अनेकों युवा चाहिए जो परेशानियों से परास्त न हो, जो मुश्किलों से मायूस न हो, बल्कि अपनी मेहनत से हर मंजिल को आसान बनाने का हौसला रखे। इसी बदलाव से सशक्त भारत के निर्माण का संकल्प पूरा होगा। यहीं से आत्मनिर्भर और विकसित भारत का रास्ता बनेगा। प्रधानमन्त्री नवदिल्ल्यां पूर्वराष्ट्रपतिनः रामनाथ कोविन्दस्य ट्रायम्फ ऑफ द इंडियन रिपब्लिकः माई लाइफ माई स्ट्रगल इति शीर्षकस्य युक्तस्य पुस्तकस्य विमोचनावसरे एतत् प्रख्यापयत्। प्रधानमन्त्री मोदी देशस्य युववंशं रामनाथ कोविन्दस्य जीवनयात्रां तस्यैव शब्देषु ज्ञातुम् अथ च तस्य लेखनानि अनुभवांश्च पठितुम् आग्रहम् अकरोत्। सः अकथयत् यत् महात्मा गान्धी, बाबा साहेब अम्बेडकरः, ज्योतिबा फूले, सावित्रीबाई फूले इत्यादयः महापुरुषाः तादृशस्य पुनर्मानितस्य भारतस्य स्वप्नम् अपश्यन् यत्र दरिद्रः वञ्चितः नागरिकः उच्चतमं पदं प्राप्नुयादिति। केन्द्रीय गृहमन्त्री अमितशाहः अद्य प्रावोचत् यत् सर्वकारः छात्र विषयम् अधिकृत्य कस्मिंश्चिदपि विषये संसदि चर्चायै तथा च प्रश्नानाम् उत्तराणि च दातुं पूर्णतया सन्नद्धो वर्तते। संसद प्रांगणे वार्ताहरैः सह सम्भाषमाणः श्री शाहः न्यगादीत् यत् सर्वकारस्य पार्श्वे गोपयितुं किमपि नास्ति। स च विचार विमर्शाय तत्परो विद्यते। आज 3 बजे तक स्पीकर साहब को वो पत्र दे दें। 3 बजे से लेकर कल 3 बजे तक सभी प्रकार की चर्चा के लिए हम तैयार हैं। मैं सदन में ही बैठूंगा, सबको सुनूंगा और सब चीजों का जवाब दूंगा। सरकार के पास छुपाने के लिए कुछ नहीं। देश की जनता के सामने सारी चीजें स्पष्ट हो जाए, दूध का दूध और पानी का पानी हो जाए।
अपरतः लोकसभायां विपक्षस्य नेता राहुल गांधी अवदत् यत् नीट प्रदर्शनकारि छात्रान् विरुध्य आरक्षकाणां विरुद्धाचरणम् अधिकृत्य विपक्षः सर्वकारात् उत्तरं याचते। संसत् परिसरे वार्ताहरैः सह संवादक्रमे असौ प्रोक्तवान् यत् विपक्षस्य रुचिः केवलं गृहमन्त्रिणः वक्तव्ये नास्ति, अपितु सर्वकारस्य उत्तरदायित्व निर्धारणेऽपि वर्तते। प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। उपराष्ट्रपतिः सीपी राधाकृष्णनवर्यः अवदत् यत् वन्दे मातरम् इत्यस्य भावेन भारतस्य स्वातन्त्र्य संघर्षं प्रेरितम्। अद्यत्वेऽपि राष्ट्रस्य परिचयं सुदृढं करोति। राष्ट्रगीतस्य सार्धैकवर्षाणां पूर्त्यवसरे संस्कृति मन्त्रालयेन आयोजिते हर घर तिरंगा द्विचक्रिकायान यात्रायां प्रतिभागिनः सम्बोधयन् सः एतत् उक्तवान्। उपराष्ट्रपतिः अवदत् यत् वन्दे मातरम् इत्यस्य शब्दैः देशभक्तिः प्रज्वलितम्, तथा च औपनिवेशिक शासनस्य विरुद्धं युद्धे प्रदेशेषु भाषासु धर्मेषु पृष्ठभूमौ च जनानाम् ऐक्यम् आनीतम्। सः वीर सावरकरस्य, नेताजी सुभाष चन्द्र बोसस्य, तिरुपुर कुमारस्य इत्यादीनां स्वातन्त्र्ययोद्धॄणां त्यागस्य स्मरणं कृत्वा तेषां साहसेन वन्दे मातरम् इत्यस्य चैतन्यं जीवितं स्थापितम् इति उक्तवान्। सर्वकारेण अद्य सूचितं यत् नेशनल एआई स्किलिंग इनिशिएटिव इत्यस्य प्रथमे चरणे प्रायः 67,000 नामाङ्कनानि जातानि। सूचना प्रसारण राज्यमन्त्री डॉक्टर एल मुरुगन वर्यः लोकसभायां लिखिते प्रत्युत्तरे अवदत् यत् आहत्य 20,600 यावत् प्रतिभागिनः प्रथमस्य चरणस्य मॉड्यूल द्वयं सम्पन्नं कृतवन्तः। सः अग्रे अवदत् यत् 52,500 यावत् प्रतिभागिनः कार्यक्रमस्य प्रथमस्य चरणस्य 4 मॉड्यूल विशेषान् सम्पूर्णं कृतवन्तः। पाठ्यक्रमं, मॉड्यूल, पाठ्यक्रमस्य अवधिः इत्यादीनां द्वितीयचरणस्य विवरणानि अन्तिमावस्थायां सन्ति। भारतीय रेलवे मन्त्रालयेन पश्चिम रेलवे मण्डलस्य गेरातपुर अहमदाबाद खण्डे चतुष्पथीय मार्ग ऊर्ध्व सेतोः निर्माणाय 53,100 कोटिरूप्यकाणां परियोजना स्वीकृता। रेलवे मन्त्रालयेन सूचितं यत् एषा परियोजना अम्ब्रेला कार्यान्तर्गतं स्वीकृतास्ति। मन्त्रालयेन स्पष्टीकृतं यत् अस्य रेल सेतुभागस्य आहत्य दैर्घ्यं 6,100 मीटरमितं यावत् भविष्यति। अमेरिकादेशस्य सेंट लुइस नगरे आयोज्यमानस्य सिंकफील्ड चषकस्य द्वितीय चक्रे भारतीय ग्रैंड मास्टर आर प्रज्ञानन्द जवाखेर सिन्दारोव इत्येतं पराजितवान्। राष्ट्रमण्डल स्पर्धायां भारतीय दलेन नाइजीरियायाः लागोस नगरे तृतीय दिवसे स्वायत्तीकृतानि 5 पदकानि। अन्ते मुख्यवार्ताः पुनः एकवारम्। सहकारिता क्षेत्रस्य संवर्धनाय वित्तीयानुदान वृद्धि विधेयकं संसदा पारितम्। गृहमन्त्री अमित शाहः प्रोक्तवान् यत् सर्वकारः सर्वेषु विषयेषु चर्चायै सन्नद्धः। संसद सञ्चालनाय विपक्षात् विहितः आग्रहः। युवानः आत्मचरितानि पठेयुः, रील्स इति युगस्य लघुमार्गान् परिहरेयुः इत्यगादीत् प्रधानमन्त्री नरेन्द्र मोदी। हर घर तिरंगा इत्यभियानं गतिं भजते। उपराष्ट्रपतिः सीपी राधाकृष्णनवर्यः अवदत् यत् वन्दे मातरम् इति भावना राष्ट्रियात्मनः सशक्तीकरणं करोति। राष्ट्रमण्डल स्पर्धायां भारतीय दलेन नाइजीरियायाः लागोस नगरे तृतीय दिवसे स्वायत्तीकृतानि 5 पदकानि। इति वार्ताः।